नमः सर्वेभ्यः सुसायं च। अद्य वृत्तिविचार कुर्मः। तत्र लक्षण द्विविधा गौणी शुद्धा चेति तत्र गौणी लक्षणा पठामः। उपचारसहिता गौणी अर्थात् यदा सादृश्यसम्बन्धेन लक्षणा भवति तदा गौणी लक्षणा। इयं गौणी लक्षणा द्विविधा सारोपा साध्यवसानभेदा। गौणी सारोपा गौर्वाहीकः गौणी साध्यवसाना गौरयम्। गौणी सारोपा लक्षणायाः उदाहरणमस्ति गौर्वाहीकः। गौणी साध्यवसाना लक्षणायाः उदाहरणमस्ति गौरयम्। अत्र हि सहचारिणः गुणाः जाड्यमान्द्यादयः लक्ष्यमाणाः अपि गोशब्दस्य परार्थाभिधाने प्रवृत्तिनिमित्तत्वम् उपयान्ति। गौरयम् इत्यत्र यदा इदं शब्देन विषयी एव निर्दिष्टः तदेव इदमुदाहरणम्, अन्यथा गाः पाठय। शुद्धा सारोपा साध्यवसाना च। शुद्धा सारोपा लक्षणायाः उदाहरणमस्ति आयुर्घृतम्। शुद्धा साध्यवसाना लक्षणायाः उदाहरणमस्ति आयुरेवेदम्। आयुः एव इदम्। आयुर्घृतमित्यादौ आयुरेवेदम् इत्यादौ च सादृश्यात् अन्यत् कार्यकारणभावादिसम्बन्धान्तरम्। आयुरेवेदम् इत्यत्र च यदा इदं शब्देन विषयी एव निर्दिष्टः तदेव इदम् उदाहरणम्, अन्यथा आयुः पीयते इत्युदाहरणं ज्ञेयम्। अनन्तरं व्यञ्जनं। व्यङ्ग्यदृष्ट्या गूढव्यङ्ग्या अगूढव्यङ्ग्या अव्यङ्ग्या इति व्यङ्ग्यं त्रिविधम्, नो चेत् व्यञ्जना त्रिविधा। व्यङ्ग्येन रहिता रूढौ सहिता तु प्रयोजने तच्च गूढम् अगूढं वा। व्यङ्ग्यप्रकाशनानुकूलशब्दव्यापारः व्यञ्जना नाम व्यङ्ग्यप्रकाशन अनुकूलशब्दव्यापारः। शब्दबुद्धिकर्मणां विरम्य व्यापार अभावः इति नयेन अभिधालक्षणां तात्पर्याख्यवृत्तीनां स्वार्थं बोधयित्वा उपक्षीणत्वे यया वृत्त्या अन्यः अर्थः बुध्यते सा वृत्तिः व्यञ्जना नाम्नी। सा शक्तिः एव शब्दस्य अर्थस्य प्रकृतिप्रत्ययादेः च व्यञ्जन ध्वनन गमन प्रत्यायनादि व्यपदेशविषया व्यञ्जना इत्युच्यते। उक्तं च साहित्यदर्पणे विरतास्वभिधाद्यासु ययार्थो बोध्यते परः सा वृत्तिर्व्यञ्जना नाम शब्दस्यार्थादिकस्य च। व्यञ्जनायां विशिष्टः शब्दः व्यञ्जकः, बोध्य अर्थः व्यङ्ग्यः। अस्याः व्यञ्जनाशक्तेः व्यवहारः नर्ममर्मज्ञाः कवयः कुर्वन्ति। इयमेव ध्वन्यार्थप्रतिपादिका शक्तिः उच्यते।
यथोक्तं ध्वनेः लक्षणं यत्रार्थः शब्दो वा तमर्थमुपसर्जनीकृतस्वार्थौ व्यङ्क्तः काव्यविशेषः सध्वनिरिति सूरिभिः कथितः। व्यञ्जना द्विविधा शाब्दी आर्थी च। शाब्दी व्यञ्जना अभिधामूला लक्षणामूला चेति पुनः द्विधा विभज्यते। यथा सुरभिः मांसं भक्षयति इत्यत्र संयोगाद्यैः अभिधया सुरभिशब्दस्य एकस्मिन्नर्थे नियन्त्रिते सति अपरस्य अप्रकृतस्य अर्थस्य यया वृत्त्या प्रतीतिः जायते सा व्यञ्जना नाम। अत्र सुरभिशब्दः अभिधया एव व्यज्यते, अतः अभिधा मूला व्यञ्जना। गङ्गायां घोषः इत्यत्र च गङ्गाशब्दे शैत्यपावनत्वात् अतिशयानां व्यञ्जनया एव प्रतिपादनं भवतीति लक्षणामूला व्यञ्जना। आर्थीव्यञ्जना तु वक्त्रबोद्धव्यकाकुवैशिष्ट्यैः सम्भवति। यथा कालो मधुः कुपितः इत्यादि श्लोके। शाब्दी व्यञ्जना शब्दात् यत्र अर्थस्य प्रतीतिः भवति सा शाब्दी व्यञ्जना इत्युच्यते। सा शाब्दी व्यञ्जना पुनः द्विविधा अभिधामूला लक्षणामूला चेति। अभिधामूला व्यञ्जना बहुअर्थस्य शब्दस्य एकस्मिन्नर्थे संयोगविप्रयोगादिभिः नियन्त्रिते सति अपरार्थबोधकारणं अभिधामूला शाब्दी व्यञ्जना। अर्थात् यत्र अनेकार्थस्य शब्दस्य वाच्यार्थः असङ्गतिकारणेन नियन्त्रितः सन् भिन्नार्थस्य प्रतीतिं कारयति तत्र अभिधामूला शाब्दी व्यञ्जना व्यापारः स्वीक्रियते। तद्यथा उक्तम् अनेकार्थस्य शब्दस्य संयोगाद्यैः नियन्त्रिते एकत्रार्थेऽप्यधिहेतुर्व्यञ्जना साभिधाश्रया। आदिशब्दात् विप्रयोगादयः। अत्र संयोगाद्यभिधा नियामकतत्त्वानि सन्ति। तदुक्तं संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिङ्गं शब्दस्यान्यस्य सन्निधिः। सामर्थ्यमौचिति देशः कालो व्यक्तिस्वरादयः। शब्दार्थस्यानवच्छेदे विशेषस्मृतिहेतवः। अस्य उदाहरणं यथा संयोगः इत्यस्य सशङ्खचक्रः हरिः इत्यत्र शङ्खचक्रयोगेन हरिः विष्णुरेव अभिधीयते। वियोगः अशङ्खचक्रो हरिः वियोगेऽपि हरिमेव। साहचर्यं भीमार्जुनौ इति अर्जुनः पार्थः। साहचर्यम् इत्यस्य उदाहरणमस्ति भीमार्जुनौ इति अर्जुनः पार्थः। विरोधः इत्यस्य उदाहरणमस्ति कर्णार्जुनौ
इति सूतपुत्रः कर्णः विरोधेन। अर्थः स्थाणुं वन्दे इत्यत्र अर्थेन स्थाणुः शिवः क्रियापदयोगात्। प्रकरणं सर्वं जानाति देवः इति युष्मदर्थे। लिङ्गं लिङ्गवशात्तु कुपितः मकरध्वजः इति कामदेवः। सन्निधिः देवः पुरारिः इति सन्निधिवशात् शिवः। सामर्थ्यं मधुना मतः पिकः सामर्थ्यं मधुशब्दः वसन्तसूचकः। सामर्थ्यं मधुना मत्तः पिकः सामर्थ्यं मधुशब्दः वसन्तसूचकः। औचित्यं पातु नो दयितामुखम् इति मुखम् औचित्यम्। देशः विभाति गगने चन्द्रः गगनदेशात् चन्द्रशशि। कालः निश्चित्रभानुः इति चित्रभानुवह्निः कालवशात् भातिरथाङ्गं क्लीबलिङ्गेन। कालः निश्चित्रभानुः इति चित्रभानुवह्निः कालवशात् भातिरथाङ्गं भातिरथाङ्गम् इत्यत्र क्लीबलिङ्गेन रथाङ्गं चक्रमिति। लक्षणामूला व्यञ्जना यस्य कृते लक्षणा उपास्यते तत् प्रयोजनं यया प्राप्यते सा लक्षणामूला शाब्दी व्यञ्जना भवति। यस्य कृते लक्षणा उपास्यते तत् प्रयोजनं यया प्राप्यते सा लक्षणामूला शाब्दी व्यञ्जना भवति। यथा गंगायां घोषे इत्यादौ। लक्षणामूला व्यञ्जना यस्य कृते लक्षणा उपास्यते तत् प्रयोजनं यया प्राप्यते सा लक्षणामूला शाब्दी व्यञ्जना भवति। यथा गंगायां घोषे इत्यादौ गंगाशब्दे शैत्यपावनत्वादि अतिशयानां व्यञ्जनया एव प्रतिपादनं भवति इति लक्षणामूला शाब्दी व्यञ्जना। यथोच्यते साहित्यदर्पणे लक्षणोपास्यते यस्य कृते तत्तु प्रयोजनं यया प्रत्यायते सा स्याद्व्यञ्जनया। यथोच्यते साहित्यदर्पणे लक्षणोपास्यते यस्य कृते तत्तु प्रयोजनं यया प्रत्यायते सा स्यात् व्यञ्जना लक्षणाश्रया। आर्थिव्यञ्जना यत्र वक्त्रबोधव्यादिवैशिष्ट्येन यया शक्त्या अन्यः अर्थः बुध्यते सा शक्तिः वृत्तिर्वा आर्थिव्यञ्जना नाम। तद्यथोक्तं काव्यप्रकाशे।
वक्तृबोधव्यकाकूनां वाक्यवाचान्यसन्निधेः प्रस्तावदेशकालादेर्वैशिष्ट्यात् प्रतिभाजुषां योऽर्थस्यान्यार्थहेतुर्व्यापारो व्यक्तिरेव सा इति। एवं वृत्तिविचाराः समाप्ताः। धन्यवादाः।